श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणिकृतविधौ वलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। अतिचिन्तनांसः साधर्म्यवैधर्म्यम् अस्माकं शास्त्राणां पुराणानां दर्शनानां मुख्यप्रयोजनं मोक्षः एव। तदर्थम् अस्माकं सर्वं क्रियते। तदेव अस्माकं न्यायशास्त्रं तर्कशास्त्रे तस्मिन् विषये बहिष्कृतः नास्ति। कथम् अस्माकं तर्कशास्त्रेण न्यायशास्त्रेण मोक्षः सिद्ध्यते इति जिज्ञासा भवेत्। अतः अस्माकं जगति यावन्ति सन्ति सर्वमपि सप्तपदार्थेषु अन्तर्भूताः इति अस्माकं द्रष्टुं यदि साधर्म्य सप्तपदार्थानां धर्मः साधर्म्यं वैधर्म्यं यदि ज्ञायते चेत् तेषां धर्मः तेषां विधर्मः धर्मः नास्ति। एतत् सर्वं ज्ञाते सति किं भवति? तत्त्वज्ञानं भवति। आत्मनि अनात्मभावं यद् वर्तते नित्यात्मकम् अनात्मनि आत्मभावं यद् विद्यते तदपि बहिष्कृतवान् भवति। अस्मिन् शास्त्रप्रकरणे पाठनेन साधर्मवैधर्म्याभ्यां तत्र तत्त्वज्ञानं सिद्ध्यति। तत्त्वज्ञानमपि निश्चयशः मोक्षः सिद्ध्यति कारणं तस्मिन् न्यायशास्त्रं तर्कशास्त्रमपि सर्वैः पठ्यते। तत्र साधर्म्यवैधर्म्यप्रकरणम् इदानीं ग्रन्थकारेण एवम् उच्यते। सप्तानामपि साधर्म्यं ज्ञेयत्वादिकम् उच्यते। सप्तानां सप्तपदार्थानां द्रव्य गुण कर्म सामान्य विशेष समवाय अभावः इति खलु सप्तपदार्थाः वर्तन्ते। तेषां सप्तानामपि साधर्म्यम् इत्युक्ते समानधर्मं किं भवति इत्युक्ते ज्ञेयत्वादिकम् इति वदति। ज्ञेयत्वम् इत्युक्ते इदानीं पदार्थानां साधर्म्यं वैधर्म्यं च वक्तुं प्रक्रमते सप्तानाम् इति। पदार्थानां साधर्म्यं किं वैधर्म्यं किम् इति ग्रन्थकारः वक्तुम् आरभते। समानः धर्मः येषां ते सधर्माः तेषां समानधर्मः वर्तते। ते सधर्माः भवन्ति तेषां भावः साधर्म्यं भवति। समानः धर्मः इति परितः अर्थः। तेषां समानधर्मः ये धर्माः समानम् इति परितः अर्थः। एवं विरुद्धः धर्मः येषां ते येषां विरुद्धः धर्मः तद्धर्मः तत्र नास्ति। विरुद्धधर्मः एव वर्तते चेत् ते वैधर्माणः भवन्ति। तेषां भावः वैधर्म्यं विरुद्धः धर्मः इति फलितः अर्थः एव वर्तते एव। तदा ज्ञेयत्वादिकं सप्तानां साधर्म्यम् इत्युक्तं खलु। ज्ञेयत्वम् इत्युक्ते किम् इति वदति ग्रन्थकारः। ज्ञेयत्वं ज्ञानविषयता एव ज्ञेयत्वम्। सा च सर्वत्र एव अस्ति। ज्ञानविषयता तु जगति सर्वत्र एव वर्तते। किन्तु अस्माकं भवति वा सर्वत्र ज्ञानम् इत्युक्ते अस्माकं मध्ये नास्ति। ईश्वरज्ञानविषयतायाः केवल अन्वयत्वात् ईश्वरज्ञानविषयं सर्वत्र वर्तते। केवलज्ञातः केवलान्वयत्वात् सर्वत्र वर्तते। अतः केवलान्वयत्वं भवति। सप्तानामपि पदार्थानां ज्ञेयत्वं वर्तते इति वदति ग्रन्थकारः। द्रव्यादयः पञ्चभावाः अनेके समवायिनः एवम् अभिधेयत्व प्रमेयत्वादिकं बोध्यम् अत्र भवति। यदा ज्ञेयत्वम् उच्यते खलु तदेव अभिधेयत्वम् उच्यते। अभिधेयत्वम् इत्युक्ते अभिधाविषयत्वं खलु। तत्र वाच्यत्वं भवति शक्तिविषयकं भवति खलु। एतदेव तदपि एवमेव सर्वत्र सप्तपदार्थेषु वर्तते। प्रमेयत्वं ज्ञानत्वम् इत्युक्ते ज्ञानत्वं भ्रमा अपि भवितुम् अर्हति प्रमा अपि भवितुम् अर्हति। प्रमेयत्वं केवलं प्रमाविषयत्वमेव यथार्थविषयत्वमेव भवति। तदपि सप्तपदार्थेषु वर्तते एव इत्युक्तं। सप्तपदार्थानन्तरं द्रव्यादयः पञ्चभावाः अनेके समवायिनः इति वदति। यदि द्रव्यादयः पञ्चभावाः मध्ये षट्पदार्थानां वर्तते खलु इत्युक्ते षण्णां पदार्थानां भावत्वं तत्र अस्माभिः स्वीकरणीयं भवति। यतः सप्तपदार्थेषु अभावपदार्थः एकः एव।
अवशिष्टाः सर्वे अपि षण्णामपि तत्र भावपदार्थानामेव तत्र साधनीयं भवितुम् अर्हति इति अस्माभिः स्वीकर्तुं शक्यते। द्रव्यादयः पञ्चभावाः अनेके समवायिनः इत्युक्तं। द्रव्यादयः पञ्चभावाः, पञ्च इत्युक्ते द्रव्यादयः, द्रव्यं गुण कर्म सामान्य विशेष पञ्चाः, एते सर्वे भावपदार्थाः अनेके समवायिनः इत्युक्ते उक्तम्। अनेके इत्युक्ते तदा किं वदामः, अनेकत्वे सति भावत्वं पञ्चानां साधनम् इति स्वीकर्तुं शक्यते। अनेकत्वे सति द्रव्य गुण कर्म सामान्य विशेषेषु अनेकत्वं वर्तते। अनेकत्वे सति भावपदार्थाः। किमर्थम् अनेकत्वं वदामः इत्युक्ते, यदि अनेकत्वं न वदामः तदा अभावे अनेकत्वं वर्तते, किन्तु अनेकत्वं न वदामः चेत् एक वदामः चेत् तत्र समवायः एकपदार्थः एव। अनेकत्वं न वदामः चेत् समवाये तत्र अतिथ्याप्तिः भवति। अतः अनेकत्वमपि आवश्यकम्। अनेकत्वे सति भावत्वम् इति किमर्थं वदामः, यदि भावत्वं न वदामः तत्र अभावपदमपि स्वीकर्तुं शक्यते, तत्र अतिव्याप्तिः स्यात्। अतः अनेकत्वे सति भावत्वं इति वक्तुं शक्यते। पञ्चानां साधनं पञ्चानाम् इत्युक्ते द्रव्य गुण कर्म सामान्य विशेषाणां साधन्यम् इति अर्थः तत्र भवति। द्रव्यादयः इत्युक्ते द्रव्य गुण कर्म सामान्य विशेषाणां साधन्यम् अनेकत्वं समवायित्वं च। अनेकत्वमपि वर्तते, समवायित्वमपि वर्तते। यद्यपि अनेकत्वम् अभावेऽप्यस्ति, अनेकत्वम् अभावे वर्तते एव, किन्तु तत्र तथापि अनेकत्वे सति भावत्वम् इत्युक्तं खलु, अभावे भावत्वं नास्ति। अतः पञ्चानां साधन्यं भवति। तथा च अनेकभाववृत्तिपदार्थ विभाजक उपाधिमत्वम् इति परितः अर्थः। पदार्थविभाजक उपाधिमत्वम् इत्युक्ते पदार्थाः सप्तपदार्थाः स्वीकृतमेव खलु, द्रव्यगुणकर्म इति। पदार्थविभाजक उपाधिमत्वम् अस्माभिः दृष्टमेव। द्रव्यत्वं गुणत्वं कर्मत्वं सामान्यत्वं विशेषत्वम् एते सर्वे अपि उपाधयः भवन्ति। तादृश उपाधिमत्वम् अभावत् अनेक, तथा च अनेक भाववृत्तिपदार्थ, अनेकत्वमपि तत्र वर्तते, भावत्वमपि वर्तते। तादृशविभाजक उपाधिमत्वम् इति परितः अर्थः। तेन प्रत्येकं घटादौ आकाशादौ च न अव्याप्तिः। आकाशादौ यतः न अव्याप्तिः, यतः आकाशः पदार्थकविभाजक उपाधिमत्वम् आकाशे नास्ति, तत्तु द्रव्यविभाजक उपाधिमत्वमेव तत्र वर्तते इति कारणात् अत्र पदार्थविभाजक उपाधिमत्वम् इति कथनात् आकाशे अतिव्याप्तिः वारिता भवति। प्रत्येकं घटादौ एकैक घटे तदा कथमस्ति, अनेकवृत्तित्वं तत्र नास्ति, अनेकभाववृत्तित्वं नास्ति इति कारणात् घटादावपि तत्र अव्याप्तिः वारिता भवति। अतः आकाशादौ घटादौ अव्याप्तिवारणाय अनेकभाववृत्ति पदार्थ विभाजक उपाधिमत्वं। पदार्थं यदि नास्ति चेत् भावत्वं षण्णाम् अवशिष्टानां षण्णाम् अभावत्वं त्यक्त्वा विहाय सर्वत्र षण्णामपि भवितुम् अर्हति खलु। अतः तत्र समवाये न भवेत्, अनेकत्वं तत्र समवाये न भवेत् इति कारणात् वक्तव्यं भवति। अभावत्वं भावत्वम् अभावत्वे न गच्छेत् इति कारणात् वक्तव्यः भवति। समवायित्वं च, समवायित्वमपि उक्तं खलु। तत्र समवायित्वम् इत्युक्ते किम् इति वदति, समवायसम्बन्धेन सम्बन्धित्वं न तु समवायत्वं सामान्यादौ अभावात् इति पञ्चपदार्थसाधन्यकरणं। पञ्चपदार्थ द्रव्य गुण कर्म सामान्य विशेषस्तु तत्र समवायित्वं च समवायसम्बन्धेन सम्बन्धित्वं न तु समवायत्वं। समवायसम्बन्धेन सम्बन्धित्वम् इत्युक्ते किं भवति, प्रतियोगित्व अनियोगित्व अन्यतरसम्बन्धेन समवायत्वम् इति स्वीकर्तुं शक्यते। समवायसम्बन्धः प्रतियोगितासम्बन्धेन कुत्र वर्तते, द्रव्य गुण कर्म सामान्य विशेषेषु वर्तते।
तदेव समवेतमिति वक्तुमपि शक्यते। तत्र प्रतियोगिसम्बन्धस्य समवेतम् इत्यपि वक्तुं शक्यते। समवायसम्बन्धः अनियोगित्वेन कुत्र वर्तते? द्रव्यं गुण कर्म त्रिषु एव वर्तते। तत्तु समवायि इत्यपि वक्तुं शक्यते अस्माभिः। अतः समवायित्वं च समवायसम्बन्धेन सम्बन्धित्वम्। अतः द्रव्य गुण कर्म सामान्य विशेषेषु पञ्चधर्माणां साधर्म्यं किं भवति? अनेकत्वे सति भावत्वं समवायित्वं च पञ्चधर्माणां साधर्म्यम् इति उच्यते। सत्तावन्तस्त्रयस्त्वाद्याः गुणादिः निर्गुणक्रियः। सत्तावन्तः इत्युक्ते अस्माभिः दृष्टमेव भवति। आद्याः त्रयः किं भवति? द्रव्य गुण कर्म ये भवन्ति खलु। आद्याः त्रयः इत्युक्ते ते सत्तावन्तः, तेषु एव सत्ताजातिः वर्तते इति अस्माभिः पठितमेव अस्ति खलु। अतः सत्तावन्तः आद्याः त्रयः। तत्र गुणादिः निर्गुणक्रियः। गुणादिः गुणादारभ्य अन्ये अपि द्रव्य सर्वेषां षट्सु अपि तेषां गुणनिर्गुणक्रियः। यतः गुणाः द्रव्ये एव भवन्ति, द्रव्यमेव आश्रयन्ति। क्रियाः कर्म अपि सर्वमपि द्रव्यमेव आश्रयति। द्रव्यं त्वक्ता गुणः कर्मः अन्यत्र कुत्रापि वर्तते न। अतः गुणादिः गुणप्रकृति गुण कर्म सामान्य विशेष समवाय अभावः। तेषु गुणमपि न वर्तते, कर्म अपि न वर्तते इत्येव सत्तावन्तः द्रव्यगुणकर्मणां सत्तावत्वम् इत्यर्थः इति। आद्यपदार्थत्रय साधर्म्यकथनम्। आद्यपदार्थत्रयम् इत्युक्ते द्रव्यगुणकर्मणां साधर्म्यम् उक्तं। गुणादिः इति यद्यपि गुणक्रियाशून्यत्वम् आद्यक्षणे घटादावधिव्याप्तं, क्रियाशून्यत्वं च गगनादावधिव्याप्तं, तथापि गुणवद् आवृत्तिधर्मत्वं कर्मवद् आवृत्तिपदार्थकविभाजक उपाधिमत्वं च तदर्थः। यदि गुणक्रियादिशून्यत्वम् इति वदामः चेत्, यदा गुणक्रियाशून्यत्वम् आद्यक्षणे घटादौ, उत्पत्तिक्षणे घटादौ गुणमपि न भवति, निष्क्रियं उत्पत्तिक्षणे निष्क्रियं निर्गुणं च तिष्ठति खलु। अतः तत्र घटादौ अतिव्याप्तं खलु लक्षणं। गुणक्रियादिशून्यत्वम् आद्यक्षणे घटादौ अतिव्याप्तं खलु। तदेव क्रियाशून्यत्वम् इति वदामः चेत् आकाशे क्रिया न भवति, अतः गगनादौ काले न भवति, दिशि न भवति। अतः गगनादौ अतिव्याप्तम् इति भवति चेत् तदार्थं स्वीकरणीयं भवति। गुणवत् आवृत्तिधर्मवत्वं। गुणशून्यत्वं गुणशून्यत्वम् इत्युक्ते गुणवद् आवृत्तिधर्मवत्वं। गुणवद् आवृत्तिधर्मवत्वं कुत्र वर्तते? कर्मवद् आवृत्तिपदार्थविभाजक उपाधिमत्वं च। कर्मवद् आवृत्ति, कर्म यत्र न भवति तावत् पदार्थ उपाधिकत्वमेव वर्तते, अत्र उपाधिमत्वमेव वर्तते, द्रव्य इति न वर्तते। अतः न हि घटत्वादिकं द्रव्यत्वादिकं वा गुणवद् आवृत्ति कर्मवद् आवृत्ति वा। न हि घटत्वादिकं, घटे द्रव्यत्वादिकं वा गुणवद् आवृत्तित्वं वर्तते वा घटे इत्युक्ते नास्ति, कर्मवद् आवृत्तित्वं वर्तते वा इत्युक्ते नास्ति। किन्तु गुणत्वादिकं तथा गुणत्वादिकमेव वर्तते। तत्र प्रथमक्षणे यद्यपि नास्ति, द्वितीयक्षणे तु तत्र गुणाः भवन्त्येव। अतः कर्म क्रिया अपि भवत्येव। अतः तत्र गुणवद् आवृत्ति वा कर्मवद् आवृत्ति वा तत्र न भवति इति। आकाशत्वादिकं तु पदार्थविभाजक उपाधिः नास्ति। किमर्थम् अत्र पदार्थविभाजक उपाधिमत्वम् इति उक्तं? कर्मवद् आवृत्तित्वं गुणवद् आवृत्तित्वमेव अलं खलु इत्युक्ते घटत्वादिके अलं भवति, किन्तु पदार्थविभाजक उपाधिमत्वम् आकाशाय गगने अतिव्याप्तिवारणाय एव उक्तम्। अदे गगनं तु आकाशं तु द्रव्येषु वर्तते, द्रव्यविभाजक उपाधिमत्वं न आकाशे वर्तते, न तु पदार्थ उपाधिमत्वं विभाजक उपाधिमत्वं तत्र वर्तते इति कारणात् तत्र अतिव्याप्तिः न भवति इति। गुणादिषट्पदार्थ साधर्म्यं। गुणादिषट्पदार्थेषु साधर्म्यं किं? गुणक्रियाशून्यत्वं। गुणक्रियाशून्यत्वम् इत्युक्ते गुणवद् आवृत्तिधर्मत्वं च कर्मवद् आवृत्तिपदार्थविभाजक उपाधिमत्वं च षण्णां गुणप्रकृति षण्णामपि साधर्म्यं भवति। सामान्यपरिहीनास्तु सर्वे जात्यादयो मताः पारिमाण्डल्यभिन्नानां कारणत्वम् उदाहृतं।
सामान्य इत्युक्ते सामान्यपरिहीनाः सामान्यं विना ये वर्तन्ते सर्वे जात्यादयः मताः सामान्यम् इत्युक्ते जाति एव खलु सामान्य इति तदा विवरणं ददाति ग्रन्थकारः सामान्य अनधिकरणत्वं सामान्यादीनाम् इत्युक्ते सामान्य विशेष समवाय अभावानाम् एतेषां किं भवति सामान्य अनधिकरणत्वं सामान्य अधिकरणत्वं कुत्र वर्तते द्रव्य गुण कर्मसु एव खलु वर्तते सामान्य विशेष समवाय अभावेषु सामान्य अनधिकरणमेव वर्तते इति तेषां सामान्य इति सामान्यादि पदार्थचतुष्टय साधनं सामान्य विशेष समवाय अभावानां साधनम् अत्र एवम् उच्यते अवशिष्टम् अन्यत् पश्यामः नमस्काराः धन्यवादाः सर्वे सन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्।